श्री हनुमद अष्टोत्तर शतनाम स्तोत्रम्। नारद उवाच सर्वशास्त्रार्थ तत्त्वज्ञ सर्वदेव नमस्कृता यत्त्वया कथितां पूर्वं रामचन्द्रेण धीमता स्तोत्रं समस्त पापघ्नं श्रुत्वा धन्योऽस्मि पद्मज। इदानीं श्रोतुमिच्छामि लोकानां हितकाम्यया वायुरंसावतरण माहात्म्यं सर्वकामदं वद मे विस्तरात् ब्रह्मन् देवगुह्यमनुत्तमम्। इति पृष्ठो नारदेन ब्रह्मालोकपितामहः नमस्कृत्य जगन्नाथं लक्ष्मीकान्तं परात्परं प्रोवाच वायुर्माहात्म्यं नारदाय महात्मने यच्छ्रुत्वा सर्वसौभाग्यं प्राप्नुवन्ति जना सदा। ब्रह्मोवाच इदं रहस्यं पापघ्नं वायुरष्टोत्तरं शतं विष्णुना लोकनाथेन रमायै कथितं पुरा। रमा ममाह यद्दिव्यं तत्ते वक्ष्यामि नारद। इदं पवित्रं पापघ्नं श्रद्धया हृदि धारय। ॐ हनुमाञ्जनापुत्रो वायुसूनुर्महाबलः रामदूतो हरिश्रेष्ठः सूर्यकेसरी नन्दनः सूर्यश्रेष्ठो महाकायो वज्री वज्रप्रहारवान् महासत्तो महारूपो ब्रह्मण्यो ब्राह्मणप्रियः मुख्यप्राणो महाभीमः पूर्णप्रज्ञो महागुरुः ब्रह्मचारी वृक्षधरः पुण्यः श्रीरामकिङ्करः सीताशोकविनाशी च सिंहिका प्राणनाशकः मैनाकगर्वभङ्गस्य छायाग्रहनिवारकः लङ्कामोक्षप्रदो देवः सीतामार्गणतत्परः रामलुङ्गीप्रदाता च सीताहर्षविवर्धनः महारूपधरो दिव्यो यशोगवननाशकः मन्त्रिपुत्रहरो वीरः पञ्चसेनाग्रमर्दनः दशकण्ठसुताघ्नस्य ब्रह्मास्त्रवशगोव्ययः दशाशल्लापपरो लङ्कापुरविदाहकः तीर्णाब्धिः कपिराजस्य कवियूथप्ररञ्जकः चूडामणिप्रदाता च श्रीवत्सः प्रियदर्शकः कौपीनकुण्डलधरः कनकाङ्गदभूषणः सर्वशास्त्रसुसम्पन्नः सर्वज्ञो ज्ञानदोत्तमः मुख्यप्राणो महावेगः शब्दशास्त्रविशारदः बुद्धिमान् सर्वलोकेशः सुरेशो लोकरञ्जकः लोकनाथो महादर्पः सर्वभूतभयापः रामवाहनरूपस्य सञ्जीवालचलभेदकः कपीनां प्राणदाता च लक्ष्मणः प्राणरक्षकः रामपादसमीपस्थो लोहितासु महाहनुः रामसन्देशकर्ता च भरतानन्दवर्धनः रामाभिषेककलोलस्य रामकार्यधुरन्धरः कुन्तीगर्भसमुत्पन्नो भीमो भीमपराक्रमः लाक्षागृहाद्विनिर्मुक्तो हिडिम्बासुरमर्दनः धर्मानुजः पाण्डुपुत्रो धनञ्जय सहायवान् बकासुरवधोद्युक्तस्तद्ग्रामपरिरक्षकः भिक्षाहाररतो नित्यं कुलालगृहमध्यगः
पाञ्चाल्युद्धवाहः सञ्जात सम्मोदो बहुकान्तिमान् विराटनगरे गूढचरः कीचकमर्दनः दुर्योधननिहन्ता च जरासन्धिविमर्दनः सौगन्धिकापहर्ता च द्रौपदी प्राणवल्लभः पूर्णबोधो व्यासशिष्यो यतिरूपो महामतिः दुर्वादी गजसिंहस्य तर्कशास्त्रस्य खण्डकः बौद्धागमविवेत्ता च सांख्यशास्त्रस्य दूषकः दैत्यशास्त्रप्रणीता च वेदव्यासमतानुगः पूर्णानन्दः पूर्णसत्त्वः पूर्णवैराग्यसागरः इति श्रुत्वा नारदस्तु वायुश्चरितमद्भुतं मुदा परमया युक्तः स्तोतुं समुपचक्रमे रामावतारजाताय हनुमद्रूपिणे नमः वासुदेवस्य भक्ताय भीमसेनाय ते नमः वेदव्यासमदोद्धार कर्ते पूर्णसुखाय च दुर्वादिध्वान्तचन्द्राय पूर्णबोधाय ते नमः गुरुराजाय धन्याय कञ्जनेत्राय ते नमः दिव्यरूपाय शान्ताय नमस्ते यतिरूपिणे स्वानन्तस्तवासुदेवाय सच्चिताय नमो नमः अज्ञानतिमिरार्काय व्यासशिष्याय ते नमः अथाभिवन्द्यपितरं ब्रह्माणं नारदो मुनिः परिक्रम्य विनिर्यातु वासुदेवं हरिं स्मरन् अष्टोत्तरशतं दिव्यं वायुसूनुर्महात्मनः यः पठेत् श्रद्धया नित्यं सर्वबन्धात् व्यमुच्यते सर्वरोगविनिर्मुक्ता सर्वपापैर्न लिप्यते राजवस्य भवे नित्यं स्तोत्रस्यास्य प्रभावतः भूतग्रहनिवृत्तिस्य प्रजावृद्धिस्य जायते आयुरारोग्यमैश्वर्यं बलं कीर्तिं लभेत् पुमान् यः पठेत् वायुचरितं भक्त्या परमया युतः सर्वज्ञानसमायुक्तः स याति परमं पदम्। श्री आञ्जनेय स्तोत्रम् अञ्जनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकम् नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरांश सम्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उरुविगोत्थिता वृक्षा मुहूर्तं कविमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्साख्याध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाक्षाद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रीलृत्यादिवर्णानाम् उच्चारणविधायकं
नमामि रामदूतां तां सर्वकार्यार्थसिद्धये ईधमानशरीरां तां राजमानमुखाकृतिं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये इक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये औषधाद्रिसमानीत दिव्यौषधिसमन्वितां नमामि रामदूतां तां सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतां तां सर्वकार्यार्थसिद्धये श्री हनुमद अष्टोत्तर शतनाम स्तोत्रम् नारद उवाच सर्वशास्त्रार्थ तत्त्वज्ञ सर्वदेव नमस्कृता यत्त्वया कथितं पूर्वं रामचन्द्रेण धीमता स्तोत्रं समस्तपापघ्नं श्रुत्वा धन्योऽस्मि पद्मज इदानीं श्रोतुमिच्छामि लोकानां हितकाम्यया वायुरंसावतरण माहात्म्यं सर्वकामदं वद मे विस्तरात् ब्रह्मन् देवगुह्यमनुत्तमम् इति पृष्ठो नारदेन ब्रह्मालोकपितामह नमस्कृत्य जगन्नाथं लक्ष्मीकान्तं परात्परं प्रोवाच वायुर्माहात्म्यं नारदाय महात्मने यच्छ्रुत्वा सर्वसौभाग्यं प्राप्नुवन्ति जना सदा ब्रह्मोवाच इदं रहस्यं पापघ्नं वायुरष्टोत्तरं शतं विष्णुना लोकनाथेन रमायै कथितं पुरा रमा ममाह यद्दिव्यं तत्ते वक्ष्यामि नारद इदं पवित्रं पापघ्नं श्रद्धया हृदि धारय ॐ हनुमाञ्जनापुत्रो वायुसूनुर्महाबलः रामदूतो हरिश्रेष्ठः सूर्यकेसरी नन्दनः सूर्यश्रेष्ठो महाकायो वज्री वज्रप्रहारवान् महासत्तो महारूपो ब्रह्मण्यो ब्राह्मणप्रियः मुख्यप्राणो महाभीमः पूर्णप्रज्ञो महागुरुः ब्रह्मचारी वृक्षधरः पुण्यः श्रीरामकिङ्करः सीताशोकविनाशी च सिंहिका प्राणनाशकः मैनाकगर्वभङ्गस्य छायाग्रहनिवारकः लङ्कामोक्षप्रदो देवः सीतामार्गणतत्परः रामलुङ्गीप्रदाता च सीताहर्षविवर्धनः महारूपधरो दिव्यो यशोगवननाशकः मन्त्रिपुत्रहरो वीरः पञ्चसेनाग्रमर्दनः दशकण्ठसुताघ्नस्य ब्रह्मास्त्रवशगोव्ययः दशाशल्लापपरो लङ्कापुरविदाहकः तीर्णाब्धिः कविराजस्य कवियूथप्ररञ्जकः चूडामणिप्रदाता च श्रीवत्सः प्रियदर्शकः कौपीनकुण्डलधरः कनकाङ्गदभूषणः सर्वशास्त्रसुसम्पन्नः सर्वज्ञो ज्ञानदोत्तमः मुख्यप्राणो महावेगः शब्दशास्त्रविशारदः बुद्धिमान् सर्वलोकेशः सुरेशो लोकरञ्जकः लोकनाथो महादर्पः सर्वभूतभयापः रामवाहनरूपस्य
सञ्जीवालचलभेदकः कपीनां प्राणदाता च लक्ष्मणः प्राणरक्षकः रामपादः समीपस्थो लोहितासु महाहनुः रामसन्देशकर्ता च भरतानन्दवर्धनः रामाभिषेककलोलस्य रामकार्यधुरन्धरः कुन्तीगर्भसमुत्पन्नो भीमो भीमपराक्रमः लाक्षागृहाद्विनिर्मुक्तो हिडिम्बासुरमर्दनः धर्मानुजः पाण्डुपुत्रो धनञ्जय सहायवान् बकासुरवधोद्युक्तस्तद्ग्रामपरिरक्षकः भिक्षाहाररतो नित्यं कुलालगृहमध्यगः पाञ्चाल्युद्धवाहः सञ्जातः सम्मोदो बहुकान्तिमान् विराटनगरे गूढचरः कीचकमर्दनः दुर्योधननिहन्ता च जरासन्धिविमर्दनः सौगन्धिकापहर्ता च द्रौपदी प्राणवल्लभः पूर्णबोधो व्यासशिष्यो यतिरूपो महामतिः दुर्वादिगजसिंहस्य तर्कशास्त्रस्य खण्डकः बौद्धागमविवेत्ता च सांख्यशास्त्रस्य दूषकः दैत्यशास्त्रप्रणीता च वेदव्यासमतानुगः पूर्णानन्दः पूर्णसत्त्वः पूर्णवैराग्यसागरः इति श्रुत्वा नारदस्तु वायुश्चरितमद्भुतं मुदा परमया युक्तः स्तोतुं समुपचक्रमे रामावतारजाताय हनुमद्रूपिणे नमः वासुदेवस्य भक्ताय भीमसेनाय ते नमः वेदव्यासमदोद्धार कर्ते पूर्णसुखाय च दुर्वादिध्वान्तचन्द्राय पूर्णबोधाय ते नमः गुरुराजाय धन्याय कंजनेत्राय ते नमः दिव्यरूपाय शान्ताय नमस्ते यतिरूपिणे स्वानन्तस्तवासुदेवाय सच्चिताय नमो नमः अज्ञानतिमिरार्काय व्यासशिष्याय ते नमः अथाभिवन्द्यपितरं ब्रह्माणं नारदो मुनिः परिक्रम्य विनिर्यातु वासुदेवं हरिं स्मरन् अष्टोत्तरशतं दिव्यं वायुसूनुर्महात्मनः यः पठेत् श्रद्धया नित्यं सर्वबन्धात् व्यमुच्यते सर्वरोगविनिर्मुक्ता सर्वपापैर्न लिप्यते राजवस्य भवे नित्यं स्तोत्रस्यास्य प्रभावतः भूतग्रहनिवृत्तिस्य प्रजावृद्धिस्य जायते आयुरारोग्यमैश्वर्यं बलं कीर्तिं लभेत् पुमान् यः पठेत् वायुचरितं भक्त्या परमया युतः सर्वज्ञानसमायुक्तः स याति परमं पदम्। श्री आञ्जनेयस्तोत्रम् अञ्जनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरांशसम्भूतं ईषणारहितं हरिं नमामि रामदूतं तं
सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उरुविगोत्थिता वृक्षा मुहूर्तं कविमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्साख्याध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाक्षाद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रीलृत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्री हनुमद अष्टोत्तर शतनाम स्तोत्रम् नारद उवाच सर्वशास्त्रार्थ तत्त्वज्ञ सर्वदेव नमस्कृता यत्त्वया कथितं पूर्वं रामचन्द्रेण धीमता स्तोत्रं समस्तपापघ्नं श्रुत्वा धन्योऽस्मि पद्मज इदानीं श्रोतुमिच्छामि लोकानां हितकाम्यया वायुरंसावतरण माहात्म्यं सर्वकामदं वद मे विस्तरात् ब्रह्मन् देवगुह्यमनुत्तमम् इति पृष्टो नारदेन ब्रह्मालोकपितामहः नमस्कृत्य जगन्नाथं लक्ष्मीकान्तं परात्परं प्रोवाच वायुर्माहात्म्यं नारदाय महात्मने यच्छ्रुत्वा सर्वसौभाग्यं प्राप्नुवन्ति जना सदा ब्रह्मोवाच इदं रहस्यं पापघ्नं वायुरष्टोत्तरं शतं विष्णुना लोकनाथेन रमायै कथितं पुरा रमा ममाह यद्दिव्यं तत्ते वक्ष्यामि नारद इदं पवित्रं पापघ्नं श्रद्धया हृदि धारय ॐ हनुमाञ्जनापुत्रो वायुसूनुर्महाबलः रामदूतो हरिश्रेष्ठः सूर्यकेसरी नन्दनः सूर्यश्रेष्ठो महाकायो वज्री वज्रप्रहारवान् महासत्तो महारूपो ब्रह्मण्यो ब्राह्मणप्रियः मुख्यप्राणो महाभीमः पूर्णप्रज्ञो महागुरुः ब्रह्मचारी वृक्षधरः पुण्यः श्रीरामकिङ्करः सीताशोकविनाशी च सिंहिका प्राणनाशकः मैनाकगर्वभङ्गस्य छायाग्रहनिवारकः लङ्कामोक्षप्रदो देवः सीतामार्गणतत्परः रामलुङ्गीप्रदाता च सीताहर्षविवर्धनः महारूपधरो दिव्यो यशोगवननाशकः मन्त्रिपुत्रहरो वीरः पञ्चसेनाग्रमर्दनः
दशकण्ठसुताघ्नस्य ब्रह्मास्त्रवशगोव्ययः दशाशल्लापपरो लङ्कापुरविदाहकः तीर्णाब्धिः कपिराजस्य कवियूथप्ररञ्जकः चूडामणिप्रदाता च श्रीवत्सः प्रियदर्शकः कौपीनकुण्डलधरः कनकाङ्गदभूषणः सर्वशास्त्रसुसम्पन्नः सर्वज्ञो ज्ञानदोत्तमः मुख्यप्राणो महावेगः शब्दशास्त्रविशारदः बुद्धिमान् सर्वलोकेशः सुरेशो लोकरञ्जकः लोकनाथो महादर्पः सर्वभूतभयापः रामवाहनरूपस्य सञ्जीवालचलभेदकः कपीनां प्राणदाता च लक्ष्मणः प्राणरक्षकः रामपादसमीपस्थो लोहितासु महाहनुः रामसन्देशकर्ता च भरतानन्दवर्धनः रामाभिषेककलोलस्य रामकार्यधुरन्धरः कुन्तीगर्भसमुत्पन्नो भीमो भीमपराक्रमः लाक्षागृहाद्विनिर्मुक्तो हिडिम्बासुरमर्दनः धर्मानुजः पाण्डुपुत्रो धनञ्जय सहायवान् बकासुरवधोद्युक्तस्तद्ग्रामपरिरक्षकः भिक्षाहाररतो नित्यं कुलालगृहमध्यगः पाञ्चाल्युद्धवाहः सञ्जात सम्मोदो बहुकान्तिमान् विराटनगरे गूढचरः कीचकमर्दनः दुर्योधननिहन्ता च जरासन्धिविमर्दनः सौगन्धिकापहर्ता च द्रौपदी प्राणवल्लभः पूर्णबोधो व्यासशिष्यो यतिरूपो महामतिः दुर्वादी गजसिंहस्य तर्कशास्त्रस्य खण्डकः बौद्धागमविवेत्ता च सांख्यशास्त्रस्य दूषकः दैत्यशास्त्रप्रणीता च वेदव्यासमतानुगः पूर्णानन्दः पूर्णसत्त्वः पूर्णवैराग्यसागरः इति श्रुत्वा नारदस्तु वायुश्चरितमद्भुतं मुदा परमया युक्तः स्तोतुं समुपचक्रमे रामावतारजाताय हनुमद्रूपिणे नमः वासुदेवस्य भक्ताय भीमसेनाय ते नमः वेदव्यासमदोद्धार कर्ते पूर्णसुखाय च दुर्वादिध्वान्तचन्द्राय पूर्णबोधाय ते नमः गुरुराजाय धन्याय कंजनेत्राय ते नमः दिव्यरूपाय शान्ताय नमस्ते यतिरूपिणे स्वानन्तस्तवासुदेवाय सच्चिताय नमो नमः अज्ञानतिमिरार्काय व्यासशिष्याय ते नमः अथाभिवन्द्यपितरं ब्रह्माणं नारदो मुनिः परिक्रम्य विनिर्यातु वासुदेवं हरिं स्मरन् अष्टोत्तरशतं दिव्यं वायुसूनुर्महात्मनः यः पठेत् श्रद्धया नित्यं सर्वबन्धात् व्यमुच्यते सर्वरोगविनिर्मुक्तः सर्वपापैर्न लिप्यते राजवस्य भवे नित्यं स्तोत्रस्यास्य प्रभावतः भूतग्रहनिवृत्तिश्च प्रजावृद्धिश्च जायते आयुरारोग्यमैश्वर्यं बलं कीर्तिं लभेत् पुमान् यः पठेत् वायुचरितं भक्त्या परमया युतः
सर्वज्ञानसमायुक्तः स याति परमं पदम्। श्री आञ्जनेयस्तोत्रम्। अञ्जनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकम् नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। आदित्यसदृशं बालम् अरुणोदयसम्भवम् नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। इंगितज्ञस्य रामस्य दूतकार्यपरायणम् नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ईश्वरांश सम्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। उरुविगोत्थिता वृक्षा मुहूर्तं कविमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋक्साख्याध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋकाक्षाद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। रीलृत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। औषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। श्री हनुमद अष्टोत्तर शतनाम स्तोत्रम्। नारद उवाच सर्वशास्त्रार्थतत्त्वज्ञ सर्वदेव नमस्कृता यत्त्वया कथितं पूर्वं रामचन्द्रेण धीमता। स्तोत्रं समस्तपापघ्नं श्रुत्वा धन्योऽस्मि पद्मज। इदानीं श्रोतुमिच्छामि लोकानां हितकाम्यया। वायुरंसावतरण माहात्म्यं सर्वकामदं वद मे विस्तरात् ब्रह्मन् देवगुह्यमनुत्तमम्। इति पृष्ठो नारदेन ब्रह्मालोकपितामह नमस्कृत्य जगन्नाथं लक्ष्मीकान्तं परात्परं। प्रोवाच वायुर्माहात्म्यं नारदाय महात्मने यच्छ्रुत्वा सर्वसौभाग्यं प्राप्नुवन्ति जना सदा। ब्रह्मोवाच इदं रहस्यं पापघ्नं वायुरष्टोत्तरं शतं विष्णुना लोकनाथेन रमायै कथितं पुरा। रमा ममाह यद्दिव्यं तत्ते वक्ष्यामि नारद। इदं पवित्रं पापघ्नं श्रद्धया हृदि धारय। ॐ हनुमाञ्जनापुत्रो वायुसूनुर्महाबलः रामदूतो हरिश्रेष्ठः सूर्यकेसरी नन्दनः। सूर्यश्रेष्ठो महाकायो वज्री वज्रप्रहारवान्
महासत्तो महारूपो ब्रह्मण्यो ब्राह्मणप्रियः मुख्यप्राणो महाभीमः पूर्णप्रज्ञो महागुरुः ब्रह्मचारी वृक्षधरः पुण्यः श्रीरामकिङ्करः सीताशोकविनाशी च सिंहिका प्राणनाशकः मैनाकगर्वभङ्गस्य छायाग्रहनिवारकः लङ्कामोक्षप्रदो देवः सीतामार्गणतत्परः रामलुङ्गीप्रदाता च सीताहर्षविवर्धनः महारूपधरो दिव्यो यशोगवननाशकः मन्त्रिपुत्रहरो वीरः पञ्चसेनाग्रमर्दनः दशकण्ठसुताघ्नस्य ब्रह्मास्त्रवशगोव्ययः दशाशल्लापपरो लङ्कापुरविदाहकः तीर्णाब्धिः कपिराजस्य कवियूथप्ररञ्जकः चूडामणिप्रदाता च श्रीवत्सः प्रियदर्शकः कौपीनकुण्डलधरः कनकाङ्गदभूषणः सर्वशास्त्रसुसम्पन्नः सर्वज्ञो ज्ञानदोत्तमः मुख्यप्राणो महावेगः शब्दशास्त्रविशारदः बुद्धिमान् सर्वलोकेशः सुरेशो लोकरञ्जकः लोकनाथो महादर्पः सर्वभूतभयापः रामवाहनरूपस्य सञ्जीवालचलभेदकः कपीनां प्राणदाता च लक्ष्मणः प्राणरक्षकः रामपादसमीपस्थो लोहितासु महाहनुः रामसन्देशकर्ता च भरतानन्दवर्धनः रामाभिषेककलोलस्य रामकार्यधुरन्धरः कुन्तीगर्भसमुत्पन्नो भीमो भीमपराक्रमः लाक्षागृहाद्विनिर्मुक्तो हिडिम्बासुरमर्दनः धर्मानुजः पाण्डुपुत्रो धनञ्जय सहायवान् बकासुरवधोद्युक्तस्तद्ग्रामपरिरक्षकः भिक्षाहाररतो नित्यं कुलालगृहमध्यगः पाञ्चाल्युद्धवाहः सञ्जात सम्मोदो बहुकान्तिमान् विराटनगरे गूढचरः कीचकमर्दनः दुर्योधननिहन्ता च जरासन्धिविमर्दनः सौगन्धिकापहर्ता च द्रौपदी प्राणवल्लभः पूर्णबोधो व्यासशिष्यो यतिरूपो महामतिः दुर्वादी गजसिंहस्य तर्कशास्त्रस्य खण्डकः बौद्धागमविवेत्ता च सांख्यशास्त्रस्य दूषकः दैत्यशास्त्रप्रणीता च वेदव्यासमतानुगः पूर्णानन्दः पूर्णसत्त्वः पूर्णवैराग्यसागरः इति श्रुत्वा नारदस्तु वायुश्चरितमद्भुतं मुदा परमया युक्तः स्तोतुं समुपचक्रमे रामावतारजाताय हनुमद्रूपिणे नमः वासुदेवस्य भक्ताय भीमसेनाय ते नमः वेदव्यासमदोद्धार कर्ते पूर्णसुखाय च दुर्वादिध्वान्तचन्द्राय पूर्णबोधाय ते नमः गुरुराजाय धन्याय कंजनेत्राय ते नमः दिव्यरूपाय शान्ताय नमस्ते यतिरूपिणे स्वानन्तस्तवासुदेवाय सच्चिताय नमो नमः अज्ञानतिमिरार्काय व्यासशिष्याय ते नमः
अथाभिवन्द्यपितरं ब्रह्माणं नारदो मुनिः परिक्रम्य विनिर्यातु वासुदेवं हरिं स्मरन् अष्टोत्तरशतं दिव्यं वायुसूनुर्महात्मनः यः पठेत् श्रद्धया नित्यं सर्वबन्धात् व्यमुच्यते सर्वरोगविनिर्मुक्तो सर्वपापैर्न लिप्यते राजवस्य भवे नित्यं स्तोत्रस्यास्य प्रभावतः भूतग्रहनिवृत्तिश्च प्रजावृद्धिश्च जायते आयुरारोग्यमैश्वर्यं बलं कीर्तिं लभेत् पुमान् यः पठेत् वायुचरितं भक्त्या परमया युतः सर्वज्ञानसमायुक्तः स याति परमं पदम्। श्री आञ्जनेयस्तोत्रम् अञ्जनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरांश सम्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरं उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उरुविगोत्थिता वृक्षा मुहूर्तं कविमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्साख्याध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाक्षाद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रीलृत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्री हनुमद अष्टोत्तर शतनाम स्तोत्रम् नारद उवाच सर्वशास्त्रार्थतत्त्वज्ञ सर्वदेव नमस्कृता यत्त्वया कथितं पूर्वं रामचन्द्रेण धीमता स्तोत्रं समस्तपापघ्नं श्रुत्वा धन्योऽस्मि पद्मज इदानीं श्रोतुमिच्छामि लोकानां हितकाम्यया वायुरंसावतरण माहात्म्यं सर्वकामदं वद मे विस्तरात् ब्रह्मन् देवगुह्यमनुत्तमम् इति पृष्ठो नारदेन ब्रह्मालोकपितामह नमस्कृत्य जगन्नाथं लक्ष्मीकान्तं परात्परं प्रोवाच वायुर्माहात्म्यं
नारदाय महात्मने यच्छ्रुत्वा सर्वसौभाग्यं प्राप्नुवन्ति जना सदा। ब्रह्मोवाच इदं रहस्यं पापघ्नं वायुरष्टोत्तरं शतं विष्णुना लोकनाथेन रमायै कथितं पुरा। रमा ममाह यद्दिव्यं तत्ते वक्ष्यामि नारद। इदं पवित्रं पापघ्नं श्रद्धया हृदि धारय। ॐ हनुमाञ्जनापुत्रो वायुसूनुर्महाबलः रामदूतो हरिश्रेष्ठः सूर्यकेसरी नन्दनः सूर्यश्रेष्ठो महाकायो वज्री वज्रप्रहारवान् महासत्तो महारूपो ब्रह्मण्यो ब्राह्मणप्रियः मुख्यप्राणो महाभीमः पूर्णप्रज्ञो महागुरुः ब्रह्मचारी वृक्षधरः पुण्यः श्रीरामकिङ्करः सीताशोकविनाशी च सिंहिका प्राणनाशकः मैनाकगर्वभङ्गस्य छायाग्रहनिवारकः लङ्कामोक्षप्रदो देवः सीतामार्गणतत्परः रामलुङ्गीप्रदाता च सीताहर्षविवर्धनः महारूपधरो दिव्यो यशोगवननाशकः मन्त्रिपुत्रहरो वीरः पञ्चसेनाग्रमर्दनः दशकण्ठसुताघ्नस्य ब्रह्मास्त्रवशगोव्ययः दशाशल्लापपरो लङ्कापुरविदाहकः तीर्णाब्धिः कविराजस्य कवियूथप्ररञ्जकः चूडामणिप्रदाता च श्रीवत्सः प्रियदर्शकः कौपीनकुण्डलधरः कनकाङ्गदभूषणः सर्वशास्त्रसुसम्पन्नः सर्वज्ञो ज्ञानदोत्तमः मुख्यप्राणो महावेगः शब्दशास्त्रविशारदः बुद्धिमान् सर्वलोकेशः सुरेशो लोकरञ्जकः लोकनाथो महादर्पः सर्वभूतभयापः रामवाहनरूपस्य सञ्जीवालचलभेदकः कपीनां प्राणदाता च लक्ष्मणः प्राणरक्षकः रामपादसमीपस्थो लोहितासु महाहनुः रामसन्देशकर्ता च भरतानन्दवर्धनः रामाभिषेककलोलस्य रामकार्यधुरन्धरः कुन्तीगर्भसमुत्पन्नो भीमो भीमपराक्रमः लाक्षागृहाद्विनिर्मुक्तो हिडिम्बासुरमर्दनः धर्मानुजः पाण्डुपुत्रो धनञ्जय सहायवान् बकासुरवधोद्युक्तस्तद्ग्रामपरिरक्षकः भिक्षाहाररतो नित्यं कुलालगृहमध्यगः पाञ्चाल्युद्धवाहः सञ्जात सम्मोदो बहुकान्तिमान् विराटनगरे गूढचरः कीचकमर्दनः दुर्योधननिहन्ता च जरासन्धिविमर्दनः सौगन्धिकापहर्ता च द्रौपदी प्राणवल्लभः पूर्णबोधो व्यासशिष्यो यतिरूपो महामतिः दुर्वादी गजसिंहस्य तर्कशास्त्रस्य खण्डकः बौद्धागमविवेत्ता च सांख्यशास्त्रस्य दूषकः दैत्यशास्त्रप्रणीता च वेदव्यासमतानुगः पूर्णानन्दः पूर्णसत्त्वः पूर्णवैराग्यसागरः इति श्रुत्वा नारदस्तु वायुश्चरितमद्भुतं
मुदा परमया युक्तः स्तोतुं समुपचक्रमे रामावतार जाताय हनुमद्रूपिणे नमः वासुदेवस्य भक्ताय भीमसेनाय ते नमः वेदव्यासमदुद्धार कर्ते पूर्णसुखाय च दुर्वादिध्वान्तचन्द्राय पूर्णबोधाय ते नमः गुरुराजाय धन्याय कंजनेत्राय ते नमः दिव्यरूपाय शान्ताय नमस्ते यतिरूपिणे स्वानन्तस्तवासुदेवाय सच्चिताय नमो नमः अज्ञानतिमिरार्काय व्यासशिष्याय ते नमः अथाभिवन्द्यपितरं ब्रह्माणं नारदो मुनिः परिक्रम्य विनिर्यातु वासुदेवं हरिं स्मरन् अष्टोत्तरशतं दिव्यं वायुसूनुर्महात्मनः यः पठेत् श्रद्धया नित्यं सर्वबन्धात् व्यमुच्यते सर्वरोगविनिर्मुक्तो सर्वपापैर्न लिप्यते राजवस्य भवे नित्यं स्तोत्रस्यास्य प्रभावतः भूतग्रहनिवृत्तिश्च प्रजावृद्धिश्च जायते आयुरारोग्यमैश्वर्यं बलं कीर्तिं लभेत् पुमान् यः पठेत् वायुचरितं भक्त्या परमया युतः सर्वज्ञानसमायुक्तः स याति परमं पदम्। श्री आञ्जनेयस्तोत्रम् अञ्जनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरांश सम्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उरुविगोत्थिता वृक्षा मुहूर्तं कविमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्साख्याध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाक्षाद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रीलृत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्री हनुमद अष्टोत्तर
सतनाम स्तोत्रम्। नारद उवाच सर्वशास्त्रार्थतत्त्वज्ञ सर्वदेव नमस्कृता यत्त्वया कथितं पूर्वं रामचन्द्रेण धीमता स्तोत्रं समस्तपापघ्नं श्रुत्वा धन्योऽस्मि पद्मज इदानीं श्रोतुमिच्छामि लोकानां हितकाम्यया वायुरंसावतरण माहात्म्यं सर्वकामदं वद मे विस्तरात् ब्रह्मन् देवगुह्यमनुत्तमम् इति पृष्ठो नारदेन ब्रह्मालोकपितामह नमस्कृत्य जगन्नाथं लक्ष्मीकान्तं परात्परं प्रोवाच वायुर्माहात्म्यं नारदाय महात्मने यच्छ्रुत्वा सर्वसौभाग्यं प्राप्नुवन्ति जना सदा ब्रह्मोवाच इदं रहस्यं पापघ्नं वायुरष्टोत्तरं शतं विष्णुना लोकनाथेन रमायै कथितं पुरा रमा ममाह यद्दिव्यं तत्ते वक्ष्यामि नारद इदं पवित्रं पापघ्नं श्रद्धया हृदि धारय ॐ हनुमाञ्जनापुत्रो वायुसूनुर्महाबलः रामदूतो हरिश्रेष्ठः सूर्यकेसरी नन्दनः सूर्यश्रेष्ठो महाकायो वज्री वज्रप्रहारवान् महासत्तो महारूपो ब्रह्मण्यो ब्राह्मणप्रियः मुख्यप्राणो महाभीमः पूर्णप्रज्ञो महागुरुः ब्रह्मचारी वृक्षधरः पुण्यः श्रीरामकिङ्करः सीताशोकविनाशी च सिंहिका प्राणनाशकः मैनाकगर्वभङ्गस्य छायाग्रहनिवारकः लङ्कामोक्षप्रदो देवः सीतामार्गणतत्परः रामलुङ्गीप्रदाता च सीताहर्षविवर्धनः महारूपधरो दिव्यो यशोगवननाशकः मन्त्रिपुत्रहरो वीरः पञ्चसेनाग्रमर्दनः दशकण्ठसुताघ्नस्य ब्रह्मास्त्रवशगोव्ययः दशाशल्लापपरो लङ्कापुरविदाहकः तीर्णाब्धिः कविराजस्य कवियूथप्ररञ्जकः चूडामणिप्रदाता च श्रीवत्सः प्रियदर्शकः कौपीनकुण्डलधरः कनकाङ्गदभूषणः सर्वशास्त्रसुसम्पन्नः सर्वज्ञो ज्ञानदोत्तमः मुख्यप्राणो महावेगः शब्दशास्त्रविशारदः बुद्धिमान् सर्वलोकेशः सुरेशो लोकरञ्जकः लोकनाथो महादर्पः सर्वभूतभयापः रामवाहनरूपस्य सञ्जीवालचलभेदकः कपीनां प्राणदाता च लक्ष्मणः प्राणरक्षकः रामपादसमीपस्थो लोहितासु महाहनुः रामसन्देशकर्ता च भरतानन्दवर्धनः रामाभिषेककलोलस्य रामकार्यधुरन्धरः कुन्तीगर्भसमुत्पन्नो भीमो भीमपराक्रमः लाक्षागृहाद्विनिर्मुक्तो हिडिम्बासुरमर्दनः धर्मानुजः पाण्डुपुत्रो धनञ्जय सहायवान् बकासुरवधोद्युक्तस्तद्ग्रामपरिरक्षकः भिक्षाहाररतो नित्यं कुलालगृहमध्यगः पाञ्चाल्युद्धवाहः सञ्जात
सम्मोदो बहुकान्तिमान् विराटनगरे गूढचरः कीचकमर्दनः दुर्योधननिहन्ता च जरासन्धिविमर्दनः सौगन्धिकापहर्ता च द्रौपदी प्राणवल्लभः पूर्णबोधो व्यासशिष्यो यतिरूपो महामतिः दुर्वादी गजसिंहस्य तर्कशास्त्रस्य खण्डकः बौद्धागमविवेत्ता च सांख्यशास्त्रस्य दूषकः दैत्यशास्त्रप्रणीता च वेदव्यासमतानुगः पूर्णानन्दः पूर्णसत्त्वः पूर्णवैराग्यसागरः इति श्रुत्वा नारदस्तु वायुश्चरितमद्भुतं मुदा परमया युक्तः स्तोतुं समुपचक्रमे रामावतारजाताय हनुमद्रूपिणे नमः वासुदेवस्य भक्ताय भीमसेनाय ते नमः वेदव्यासमदोद्धार कर्ते पूर्णसुखाय च दुर्वादिध्वान्तचन्द्राय पूर्णबोधाय ते नमः गुरुराजाय धन्याय कञ्जनेत्राय ते नमः दिव्यरूपाय शान्ताय नमस्ते यतिरूपिणे स्वानन्तस्तवासुदेवाय सच्चिताय नमो नमः अज्ञानतिमिरार्काय व्यासशिष्याय ते नमः अथाभिवन्द्यपितरं ब्रह्माणं नारदो मुनिः परिक्रम्य विनिर्यातु वासुदेवं हरिं स्मरन् अष्टोत्तरशतं दिव्यं वायुसूनुर्महात्मनः यः पठेत् श्रद्धया नित्यं सर्वबन्धात् व्यमुच्यते सर्वरोगविनिर्मुक्तो सर्वपापैर्न लिप्यते राजवस्य भवे नित्यं स्तोत्रस्यास्य प्रभावतः भूतग्रहनिवृत्तिश्च प्रजावृद्धिश्च जायते आयुरारोग्यमैश्वर्यं बलं कीर्तिं लभेत् पुमान् यः पठेत् वायुचरितं भक्त्या परमया युतः सर्वज्ञानसमायुक्तः स याति परमं पदम्। श्री आञ्जनेयस्तोत्रम् अञ्जनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकम् नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरांश सम्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उरुविगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्साख्याध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाक्षाद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रीलृत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं
सर्वकार्यार्थसिद्धये ईधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये।